गणपतये नमः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः गीताध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनी अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोऽस्तु देव्यासविशालबुद्धे फुल्लारविन्तायदपत्रनेत्र येन त्वया भारदतैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तौत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थोवल्सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोपला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्थीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवजः सरोजममलं गीतार्थगन्धोत्कडं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारदपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्खुं लङ् यदे गिरिम् यत्कृपात्तमहं वन्दे परमानन्दमाधवम् यं ब्रह्मावरुणेन्द्ररुद्रमरुदः स्तुन्वन्दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्तीयं सामगाः ध्यानावस्थितद्गतेन मनसा पश्यन्तीयं योगिनो यस्यान्दं न विदुः सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः हरि ओम्